ായണ അഖില ഗുരു നമസ്തേ നാരായണീയം ദശകം അറുപത്തി ഏഴ് ഭഗവാൻ മറഞ്ഞു ഗോപികളെ ദുഃഖിപ്പിച്ചതും വീണ്ടും പ്രത്യക്ഷപ്പെട്ട അധികം സുഖിപ്പിച്ചതും ത്വയാ സമാസാദിത സമാസാദിതോല असीममानन्दवरम् प्रपन्नाः महान्दमाबु मदमम्बुजाते सौ मयि मय्यमायम् रमापदिर्विश्वमनोभिरामः इति स्म सर्वाः कलिदाभिमानाः तावद जात गर्वाम् अधिप्रियाङ्गो भवदोम् मुरारे भवानुपादाय गतो विदूरम् तया सह स्वैर विहारकारी तिरोहितेद त्वयि जाततापाः समम् समेताः कमलाय ताक्ष्यः वने वने त्वाम् परिमार्जयन्द्यत इषादमाबुर्भगवन्नपारम् हा चूद हा चम्बककर्णिकार हा मल्लिके मालदिबालवल्यः बालवल्यः किम्बीक्षिदो नो हृदयैकचोरक इत्यादितास्त्वत् प्रवणाविलेपुः निरीक्षितोऽयम् न हि पङ्गजाक्षः पुरोममेत्या कुलमालपन्दी त्वाम् भावना चक्षुषि वीक्ष्य काचित् ताबंसहीनाम् दिगिणी चकार त्वदात्मिकास्तायमुना तडान्दि तवानुचक्रु किल चेष्टितानि विजित्य भूयोऽपि त्वया विमुक्ताम् ददृशुच्छ ततः समं ता विपिने समन्दाद् तमोऽवतारावधिमागयन्द्यः पुनर्विमिश्रा यमुना तडान्दे कृशं विलेपुच्छ जगुर्गुणां स्ते तदा यदा सङ्गुलमानसानाम् व्रजाघनानाम् करुणैक सिन्धो जगत्रयी मोहन मोहनात्मा त्वम् प्रादुरासीरयि मन्दहासी सन्निक्त सन्दर्शनमात्मकान्दम् त्वाम् वीक्ष्य तन्वयः सगसा तदानीम् किम् किम् न चक्रुः प्रमदादिबाराद् गदात् पालय मारुतेश सर्वत्र गोविन्द नाम सङ्गीर्तनम् गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन्नमस्ते हरे कृष्ण गुरुवायुरप्पा नारायण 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 समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु हरे कृष्ण गुरुवायुरप्प